ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता ध्यानम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तककेशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधना बोधितम्। लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयात् भारतपङ्कजं कलिमल प्रध्वंसिन श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः। देवाय तस्मै नमः। अथ श्रीमद्भगवद्गीता श्लोकाः। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवश्चैव किमकुर्वत सञ्जय दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्योपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मां व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासः भीमार्जुनसमायुधि विधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चैकितानः काशिराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैलश्च नरपुङ्गवः युधामनुष्यविक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्वे एव महारथाः अस्माकं तु विशिष्टाय तान् निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि। भवान् भीष्मश्च कर्णश्च कृपश्च समतिञ्जयः अश्वत्थामा विकर्णश्च समदत्तिः तथैव च अन्ये च बहवः शूरा मदर्थे तिक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तद्मे तेषां बलं भीमाभिरक्षितम् अयनेश्च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनेन नर्षं कुरुद्धः पितामहः सिंहनादं विनद्युच्चैः शङ्खं दद्मो प्रतापवान् ततः शङ्काश्चभैर्यश्च पणमाणकगोमुखाः सहसैवाभ्यनन्तः स शब्दस्तुमुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति सिन्दने स्थितो माधवः पाण्डवश्च दिव्यं शङ्को बृहद्वधुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पौण्ड्रं दद्मं महाशङ्कं भीमकर्मा मृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नहुलः सहदेवश्च सुघोषोणपुष्पकौ काशीश परमेश्वासश्च शिखण्डी च महारथ धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथ्वीपते सौभद्रश्च महाबाहु शङ्कान् दद्मः पृथक् पृथक् स घोषो दातराष्ट्राणां हृदयानि विदारयत् नभश्च पृथ्वीं चैव तुमुलो निनादयन् अथ व्यवसितान् दृष्ट्वा दातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुर्द्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते सेनयोर्भिर्मध्ये रथं स्थापयाम्यच्युता यावदेतान् निरीक्ष्येम योद्धुकामान् अवस्थितान् कैर्मया स योद्धव्यम् अस्मिन् रणसमुद्यमे युत्स्यमानानवेक्षेयम् एतत्र समागताः धातराष्ट्रस्य दुर्बुद्धेः युद्धे प्रीतिकीर्षवः ये मुक्तो ऋषिकेशो गुडाकेशेन भारतसेनयोर्भिर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः
सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुनिति तत्र अपश्यस्थितान् पार्थ पितॄन् पितामहान् आचार्यान् मातॄन् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोर्भियोरपि तान् समीक्ष्य कौन्तेय सर्वान् बन्धूनां स्थितान् कृपया पर्याविष्टो विषिदन्नमब्रवीत् तुष्टुमिमं सुजनं कृष्ण युत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तात् त्वक्चैः परिदह्यते न च शक्नोमि अवसातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोन् पश्यामि हत्वा च जनमाहवे आकाङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च ते मे अवसिता युद्धे प्राणाः त्यक्त्वा धनानि च आचार्या पितरपुत्र तथैव च पितामहः मातुला श्वशुरा पौत्रा शाला सम्बन्धिनस्तथा एतान् नन्तुमिच्छामि यतो मधुसूदन अपि त्रैलोक्यराजस्य हेतो किं न मही कृते निहत्य दातराष्ट्रान् का प्रीतिः स्यात् जनार्दन पापमेव आचरेदस्मान् हत्वैतानाथतायिनः तस्मान्नर्हा वयं हन्तुं न दातराष्ट्रान् सुबान्धवान् स्वजनमि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपतचेतसः कुलक्षयं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितं कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवात्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलश्रेयः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो येषां लुप्तपुण्योदकक्रिया दोषैरेतैः कुलज्ञानं वर्णसङ्करकारकैः उत्सद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति जनशुश्रुमा अहो बत महत्पापं कर्तुं योसिता वयं यद्राजस्य कुलोभिनं हन्तुं सुजनमुद्यताः यदि माम प्रतिकारम् अशस्त्रं शस्त्रपाणयः दातराष्ट्रारणे तन्मे क्षेमतरं भवेत् एवमुक्त्वा अर्जुन संख्ये रतोपविशत् विसृज्य शिशिरं चापं शोकसमुद्रमानसः तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः कुतस्वाकश्मलमिदं विषमे समुपस्थितम् अनार्जुष्टमस्वर्गमकीर्तिकरमर्जुन क्लैब्यं मासमपार्थ नैतत्त्वैपवद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप कथं भीष्मं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरुन् हत्वा हि महानुभावान् श्रेयो भुङ्क्तुं वैक्ष्यमपि ह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीय भोगान् रुद्रप्रदितान् न चैतदुद्मकतनुनो गुर्ये यद्वा जयेम यदिवानुजयुः यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखेतार्थराष्ट्राः कार्पण्यदोषोपतस्भावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यादिच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नवृद्धं राज्यं सुराणामपि चाधिपत्यम् एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न युत्स इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तं वाच ऋषिकेश प्रसन्निव भारत सेनयोर्भिर्मध्ये विषीदन्तमिदं वचः अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं निमे जनाधिपाः न चैव न भविष्यामः सर्वे विमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ते धीरस्तत्र न मुह्यति मात्रा स्पर्शा सुकौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तान् तितिक्षस्व भारत यं न वितेन् आगमापायिनो नित्यान् तान् तितिक्षस्व भारत यं न व्यथेन्ते ते पुरुषं पुरुषस्य सपदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दुष्टोऽन्तः स्वनयोः सुतदर्शिभिः अविनाशि तद्विद्धि येन सर्वमिदं ततं विनाशमभ्यस्य स न कश्चित् कर्तुम् अर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत येनं वेत्ति अन्तारं निश्चयेन मन्यते यतम् उभतो न विजानीतो नायं हन्ति नन्यते न जायते मृते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यमेन भजमव्ययं कथं स पुरुषः पार्थक् अङ्घातयति अन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शुष्यति मारुतः न चैनं क्लेदयन्त्यापो न शुष्यति मारुतः अच्छेद्योऽयमदह्यूयम् अक्लाद्य अच्छेद्योऽयमदह् अच्छेद्योऽयमद
अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोषेव च नित्यः सर्वगतः साणुरचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमिच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्ममृतस्य च तस्मादपर्यायर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैन्यम् अन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमोऽध्युयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधिध्यात्क्रियस्य न विद्यते यदृच्छया च उपपन्नं स्वर्गद्वारमुपावृतं सुखिन क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमं धर्म्यं सङ्ग्रामं न अथ चेत्त्वं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिः मरणादिरिच्यते भयाद्रणादुप्रतं मन्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्य वदांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तः सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसि महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैव पापमप्स्यसि येषा ते भीता साङ्ख्ये बुद्धिगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिकमनाशोऽस्य प्रत्यवायन विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् यस्यात्मिका बुद्धिः एके कुरुनन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्य पश्यतः वेदवादरथा पार्थ नान्यदस्येति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म प्रदां क्रियाविशेषबोधां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया पृथचेतसां व्यवसायात्मिका बुद्धिः समाधो न विधीयते त्रैगुण्यविषया वेदा निस्त्रिगुण्यो भवार्जुन निद्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् निद्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावनर्थ उदपाने सर्वत्र सम्प्लुतोदके तावन् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुः मा ते सङ्गोऽस्त्व कर्मणि योगस्य कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समभूत्वा समत्वं योग उच्यते दूरेण यवरं कर्म बुद्धियुगात् धनञ्जय बुद्धौ शरणमनुच्च कृपणाफलहेतवः बुद्धियुक्तो जिहातिह उभे सुप्तदुष्कृते तस्माद् योगयुज्यस्य योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदगच्छन्ति नामयम् यदा ते मोकदिदं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव सिद्धधिः किं प्रभाषेत किमासीत व्रजेत किं प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येव आत्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु अनुद्विग्नमनाः सुखेषु गतस्पृहः वीतरागभयक्रोधस्थितिर्मनुच्यते यः सर्वत्रानभिस्नेहः तत्र प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मोऽङ्गानिव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यतितो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्तासीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसत्सङ्गस्येषु उपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिभ्रमः स्मृतिभ्रंशात् बुद्धिनाशात् बुद्धिनाशात् प्रणश्यति रागद्वेषयुक्तेषु विषयान् निश्चरन् आत्मविषये विधेयात्मनः प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न च युक्तस्य भावना न च भावेत शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां चरितां यन्मनो न विधीयते तदस्य हरति प्रज्ञां वायुनाहं वाम्बसि तस्मात् यस्य महाभावो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनं प्राप्य विमुह्यति एषा ब्राह्मी स्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं गच्छति जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि गुह्रे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि मे तदेकं वद निश्चित्य येन श्रीहमाप्नुयाम् लोकेऽस्मिन् द्विधा निष्ठा पुरा प्रोक्ता मया नघ
ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च स निस्सनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि चातिष्ठति कर्मकृत् कार्यते अवश्यकर्म सर्वप्रकृतिर्गुणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् मूढत्वं मिथ्याचारस्य उच्यते यस्मिन्द्रियाणि मनसा निम्नारभ्यते अर्जुन कर्मेन्द्रिये कर्मयोगमसक्तः स विशिष्यते नीतं कुरु कर्मत्वं कर्मज्यायुः कर्मण शरीरयात्रापि च तेन प्रसिद्धेद कर्मणः यज्ञार्थात् कर्मण्यन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्ते मुक्तसङ्गसमाचर स यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसवेषोध्वम् ईशवोष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमाप्सत इष्टान् भोगानि वो देवाः दास्यन्ते यज्ञभाविताः ते दत्तान् प्रदायभ्यः यो भुङ्क्ते तेनैव सः यज्ञशिष्टाशिनि सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते तु गं पाप ये पचिन्तात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्नसम्भवः यज्ञात् भवति पर्जन्य यज्ञकर्मसम्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्त्यते ह्यः अघायुरुद्यानमं मोघं पात स जीवति यस्वात्मतरेव स्यात् आत्मतप्तश्च मानवः आत्मनेव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनातु नाकृतेने कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो हि आचरन् कर्म परमाप्नोति पुरुषः कर्मणैव संसिद्धिम् आस्थिता जनकालः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठ तत्तेव जन स यत्प्रमाणं कुरुते लोकसदनुवर्तते न मे पार्थास्ति कर्तव्यं तिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्तेव च कर्मणि यदि ह्यं न वर्तेयं जातकर्मणि अतन्दितः ममात्मान् वर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपान्याम् इमाः प्रजाः सक्ता कर्मण्यविद्वांसो सक्ता कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांस्तथा सक्तः कुर्यात् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत ज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेर्क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारो विमूढात्मा कर्ताहमिति मन्यते तत्त्वेत्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्य धर्मचेतसा निराशेत् निर्ममो भूत्वा युद्धस्य विगतज्वरः इमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो निश्चिन्तो मुच्यन्ते तेऽपि कर्मभिः एत्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानं विमूढास्तान् विद्यष्टान् चेतसः सदृशं चेष्टते सस्या प्रत्यज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न चेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् सधर्मो विगुणः परधर्मात् सुनिष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावहः अथ केन प्रयुक्तोऽयं पापं चरित पुरुषः अनिचनपि वार्ष्णेय बलादिव निजितः कामैष क्रोधैष रजगुणसमुद्भवः माशनो मां पाप्मा विद्येनं विद्येनं इह वैरिणम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन चेतोर्भिनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण अनलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहितेष ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाणादौ नियमभ्यर्षभ पाप्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतः सः एवं बुद्धेः परं बुद्ध्वा संसभ्यात्मानमात्मना ये शत्रुं महाबाहो कामरूपं दुरासदम् इमं विवसते योगं प्रोक्तवान् अहमभिवसवान् मनवे प्राह मनुरीक्षो कविब्रवीत् एवं परम्परा प्राप्तम् इमं राजेषु विदुः सकालने हमत योगो नष्टपरन्तप सैवायं मया तेद्य योगप्रोक्तो प्रार्थना भक्तोऽसि मे सखा चेति रहस्यं हीतदुत्तमम् अपरं भवतो जन्म परं जन्म विवस्वतः अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवान् इति बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्यात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवामात्मायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्वादेहं पुनर्जन्म नैति मामेति सुरजन वीतरागभयक्रोधा मन्मया मां पाश्रिताः बहवो ज्ञानतपसा पूता मद्भवमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्तमानं वर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्ते देवताः क्षिप्रं हि मानुष्ये लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारं मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मे फले स्पृहा इति मां यो विजानाति कर्मभिर्न स बध्यते
एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्मेति कवयप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यः बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मह्यः पश्येत् कर्मण्यकर्मह्यः पश्येत् अकर्मणि च कर्मह्यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्म कृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिता ज्ञानदग्धकर्माणं तमः पंडितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतुत्वो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि दैव किञ्चित् करोति सः निराशीर्यते चित्तात्मा त्यक्तस्वरपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो मत्सरः समसिद्धौ सिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः यज्ञाय च ततः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्मणि ब्रह्मगुणं ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना देवमेवापरिज्ञं योगिनः परिपासते ब्रह्माग्नौ अपरिज्ञं यज्ञेन उपजुह्वति श्रोत्रादीन इंद्रियाण्यन्ये सम्माग्निषु जुह्वति शब्दादीन विषयान्यन्ये इंद्रियाग्निषु जुह्वति सर्वाणि इंद्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नो जुह्वति ज्ञानदीपिते द्रव्यज्ञासपो यज्ञ योगज्ञासतः परे स्वाध्याय ज्ञानयज्ञास्य इतः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापान गतिरुद्ध्वा प्राणायामपरायणाः अपरे निदाहाराः प्राणान् प्राणेषु जुह्वति सर्वे पेते यज्ञविदो यज्ञक्षप्तकल्मषाः यज्ञशिष्टामृतो भुजो यान्ति ब्रह्मसनातनं नायं लोकोऽस्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञामि तदा ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् येन ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाति ज्ञानज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहं येन व्याससि पाण्डव येन भूतानि शिष्येण दक्षसात्मनितो मयि अपचेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेन वृजनं सन्तरिष्यसि यथैधां समिदोऽग्निं भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न ज्ञानेन सदृशं पवित्रं हि विद्यते तत्स्वयं योगसंसिद्धः कालेन आत्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः सम्यक्तेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् क्षीणाधिगच्छति अज्ञश्चार्थदानश्च संशयात्मा विनश्यति नायं लोकोऽस्य न पुरो न सुखं संशयात्मनः योगसन्निष्ठकर्माणं ज्ञानसञ्चितसंशये आत्मवन्तं न कर्माणि निबद्धन्ति धनञ्जय तस्मात् अज्ञानसम्भूतं प्रसं ज्ञानासनात्मनः चित्तेन संशयं योगम् आतिष्ठोत्तिष्ठ भारत संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेयेतेरेकं तन्मे ब्रूहि सुनिश्चितम् संन्यासः कर्मयोगश्च निःश्रेयसकरावभौ तेस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते नियस्य नित्यस्य न्यासि यो न द्वेषि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यासीत सम्यक् बहिर्विन्दते फलं यत् साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्मन् चिरादिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणि निरतेषु वर्तन्ते इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपद्मवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् युक्तकामकारेण फलसुक्तो फलेसक्तो निबध्यते कामकारेण फलेसक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्य सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्य प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां ज्ञानेन तु तज्ज्ञानं ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषाम् आदित्यवत् ज्ञानं प्रकाशयति तत्परं तद्बुद्धेस्तदात्मानस्तन्निष्ठा तत्परायणः तद्बुद्धेस्तदात्मानस्तन्निष्ठा तत्परायणाः गच्छन्ति पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव शुभाके च पण्डिताः समदर्शिनः इह तर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषिमि समब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न पुरुषयेत् प्रियं प्राप्य नोदिजेत् प्राप्य चाप्रियं स्थिरबुद्धिसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेषु सत्तात्मा विद्यतात्मेत् सुखं स ब्रह्मयुक्तात्मा सुखमक्षयमश्नुते यैः संस्पर्शजा भोगा दुःखयोनिनेव ते आद्यन्तवन्तकं ते न तेषु रमते बुधः शक्नोति वयस्सोढुं प्राक्षरिर्विमोक्षणात् काम क्रोधोद्भवं वेगं सयुक्त ससुखी नरः योऽन्तः सुकोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं विषयक्षीणकल्मषाः
छिन्न द्वैधा यथात्मान सर्वभूते इति रताः कामक्रोधवियुक्तानां यतीनां यतिचेतसां अभितो ब्रह्मनिर्वाणं वर्तते यदात्मनां स्वशान् कृत्वा बहिर्बाह्यान् चक्षुषेवान्तरे भ्रुवोः प्राणापानौ समकृत्वा नासाभ्यन्तरचारिणौ यतीन्द्रियमनो बुद्धिर्मुमुक्षपरायणः विगतेच्छा भयक्रोधो यस्सदा मुक्त एव सः भोक्तारं विघ्नतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति अनाश्रित कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च निर्निग्नः च स सन्यासी च योगी च अनाश्रित कर्मफलं कार्यं कर्म करोति यः स सन्यासी च योगी च न निर्लग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न हि सन्न्यास्य संकल्पो योगी भवति कश्चन आरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मसु न सज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानम् आत्मानमवसादयेत् आत्मैव आत्मनो बन्धुः आत्मैव पुरात्मनः बन्धुरात्मात्मनस्य येनात्मैव आत्मना जितः अनात्मनस्य शत्रुत्वे वर्तेत आत्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कुटुसो जितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रायुदासीन मध्यस्य देशबन्धुषु साधुषु च पापेषु सम्बुद्धिर्विशिष्यते योगी इञ्जित सततम् आत्मानं लस्य स्थितः एकाकीति चित्तात्मा निराशिरपरिग्रहः शुचौ देशे प्रतिष्ठापसि रमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रिया पुरुषास्निञ्जात् योगमात्मशुद्धये समकायशिरगृहं दार्यन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं समदिश चानुलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनस्संयम्य मच्चित्तो युक्तासितुं परः युञ्जन्नेवं सदात्मानं योगी नीतमानसः शान्तिं निर्वाणं ब्रह्म मत्संसामति गच्छति नातश्चिन् तस्य योगस्य न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जागृतो न चार्जुन युक्ताहारविहारस्यक्तचेष्टस्य कर्मसु मुक्तस्वप्नाबोधस्य योगो भवति दुःखः यदा विनीतं चित्तम् आत्मन्यवतिष्ठते विस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो निङ्गते सोपमा स्मृता योगिनो यत् चित्तसंयुतयोगमात्मनः यत्र परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलत् तत्त्वतः यं लब्ध्वा चापरं लाभम् अनित्यनादिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगवियोगं योगसञ्जितं स निश्चयेन युक्तो योगो निर्विण्णचेतसा संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनिर्मम समन्ततः शनैः शनैः दुर्परमेत् बुद्ध्या दुरितकृत्या आत्मसंसमनं कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरते मनश्चञ्चलमस्थिरं ततस्ततो नियम्येत् आत्मनिवशं नयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति चान्तरसं ब्रह्मभूतम् अकल्मषम् युञ्जन्नेयं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पृश्यम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च पश्यति यो मां पश्यति सर्वत्र सर्वं च मे पश्यति यो मां पश्यति सर्वत्र सर्वं च मे पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजते कृतमासितः सर्वथा वर्तमानोऽपि स योगी मे वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योजना सुखं वा यदि वा दुःखं स योगी परमो मतः योऽयं योगः स्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् असंशयं महाबाहो मनोदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असम्यतात्मनो योगो दुष्प्रापिति मे मतिः वश्यात्मनाथ तथा शक्योमाप्तुमुपायतः अयति श्रद्धयोपेतो योगचलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिनो भयभ्रष्टचिन्ना ब्रह्मणश्यति अप्रतिष्ठो महाबहो मूढो ब्रह्मणपति एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषत त्वन्य संशयस्यास्य चेतना नैव पद्यते पार्थ नैवेह नाम त्रिविनाशस्य च विद्यते नहि कल्याणकृत कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकानुषयित्वा शाश्वती समा शुचिनां श्रीमतां गृहे युगो भ्रष्टो विजायते अथवा युगनमेव कुले भवति धीमताम् एतद् दुर्लभतरं लोके जन्मेति तत्र तं बुद्धिसंयोगं लभते पौरुधेहिकं वितते च ततो भूय संसिद्धः कुरु नन्दन पूर्वाभ्यासेन तेनैव हिते ह्योषोऽपि स जिज्ञासुरपि योगस्य च ब्रह्माति वर्तते प्रयत्नादितमानसि योगी संसिद्ध किल्बिषः अनेकजन्म संसिद्ध ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मादिति भवार्जुन योगिनामपि सर्वेषां मद्गते अन्तरात्मना श्रद्धावान् भजते ये मां समे युक्ततमो मतः श्रद्धावान् भजते यो मां समे युक्ततमो मतः मय्या सक्तमना पार्थ योगमुञ्जन्मदाश्रय असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्यामि शेषतः ये ज्ञात्वा नेह भूयन्ति ज्ञातमवशिष्यते मनुष्याणां सहस्रेषु कश्चिदेतत् सिद्धे यतां सिद्धानां कश्चिन् मां वेति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कार इत्येनं भिन्ना प्रकृतिस्तदा अपरेमितस्वन्यां प्रकृतिमिति मे परां जीवभूतां महाभावो येदं धारयते जगत्
एतद्योनीनि भूतानि सर्वाणि एतद्योनीनि भूतानि सर्वाणि तुपधारय हम कृष्णस्य जगतः प्रभवप्रलस्तथा मत्तप्रतरन्नान्यत् किञ्चिदस्य धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि सूर्योः पर्णः सर्वेदे शब्दके पौरुषं ऋषु पुण्यगन्ध पृथिव्याञ्च तेजश्चास्मि भावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्युत् पार्थः सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामर्गवर्जितं धर्मविरुद्धो भूतेषु कामसुन्दरदर्शभः ये चैव सात्विका भावरासः समसाश्च ये मत्तैवेति तान् विद्धि न त्वं तेषु ते मयि तिभिर्गुणमैर्भावे एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्यं दैवी एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा माया परतज्ञान असर्वभावाश्रिताः चतुर्विधा भजन्ते मां जनाः सुखिनोऽर्जुन अर्थो जिज्ञासुरर्थात् ज्ञानी च भरतर्षभ तेषां ज्ञाने नित्ययुक्त एकभक्तिः शिष्यते प्रियो ज्ञानयोक्त्यर्थं मां तुज प्रियः उदारा सर्ववेते ज्ञानित्वात्मविमूढम् आसित सैक्रात्मा मां त्वां गतिं बहुनां जन्मनामन्ते ज्ञानान् मां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभः कामैश्चैश्चैरुतज्ञाना प्रपद्यन्ते निदेवताः तं तं नियमास्तय प्रकृत्यानिता स्वया यो यो यां यां तान् भक्तिं श्रद्धार्जितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव दधाम्यहं ततया श्रद्धया युक्ते तस्याराधनमीयते लभते च तत् कामान् मयि वितानितान् अन्तवत्तु परं तेषां तद्भुतमेधसां देवान् देवजयान्ति मद्भक्तान्ति मामपि अव्यक्तमित्यमापन्नं मन्यन्ते मां बुधयः परं भावमजनन्तु ममाविम् अनुत्तमम् नाहं प्रकाश सर्वस्य योगमाय समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्यं वेदां संहितानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परं तत्र येषां पन्थगतं पावं जनानां पुण्यकर्मणां ते द्वन्द्वमोहमुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य तन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधिज्ञं च वेदु प्रयाणकाले च मां ते विदुरुक्तचेतसः किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधिज्ञ कथं प्रोक्तः देस्मिन् मधुसूदन प्रयाणकाले च कथं नियुषीन्तात्मभिः अक्षरं ब्रह्म परमं स्वभावाध्यात्मुच्यते भूतभावोद्भवकरो विसर्गकर्म संजितः अधिभूतं शिरोभाव पुरुषश्चादिदैवतम् अधिज्ञेयमात्र देहदेवृताम्बर अन्तकाले च मामेव स्मृत्वा कलेवरं विप्राति समुद्भावं याति नास्ति संशयः यं यं वापि स्मरणभावं त्यजित्यन्ते कलेवरं तं तवेति कौन्तेय स तद्भावः भावितः तस्मात् सर्वेषु कालेषु मामनुस्मृत्य च मयर्पितं मनोबुद्धिर्मामे वैश्यस्य संशयः अभ्यासयुक्तेन चेतसा नानगामिना परमं पुरुषं दिव्यं याति पार्थान् चिन्तयन् कविं पुराणमनुशासितारमणोरण्यां स्मरस्मृध्य तरस्य दातारमचिन्तरूपम् आदित्यवर्णं तपस्य प्रस्तात् कविं पुराणमनुशासितारमणोरण्यां स्मरस्मृध्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः प्रस्तात् प्रयाणकाले मनसाचरेण भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सदं परं पुरुषमुपैति दिव्यम् यक्षरं वेदो विदो वदन्ति विशन्ति यत् यतो वीतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृद्य निरुध्य च बोध्यादय आत्मनः प्राणम् आसितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् ये प्रयाति त्यजन् देहं स्याति परमां गतिम् अनन्यचेता सततं यो मां स्मरते नित्यशः तस्याहं सुलभपार्थ नित्यस्य योगिनः मां प्रीत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नोति महात्मानं संसिद्धिं परमां गता आब्रह्मभुवनालोका पुनरात्मर्जन मां प्रीत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तं यः हृदि ब्रह्मणो विदुः रात्रिमिव सहस्रान्तं ते होरात्रविदो जनाः अव्यक्ताद्व्यक्ते सर्वा प्रभन्तिरागम्ये रात्रागम्ये प्रलीयन्ति तत्रैवाव्यक्तसंज्ञके भूतग्रामसयैवायं भूत्वा भूत्वा प्रलीयते प्रात्राग्मे वशपार्थ प्रभवतिरागम्ये परस्मात् भावोऽन्यो युक्ता सनातनः यस्य सर्वेषु भूतेषु नश्यति विनश्यति अव्यक्तोऽक्षर इत्युक्तः परमां अव्यक्तोऽक्षर इत्युक्तः तमाहु परमां गतिं यं प्राप्य निवर्तन्ते तद्धाम परमं मम पुरुषस्य परपार्थः भक्त्या लभ्यस्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वविदं ततं यत्र काले आवृत्तिं च योगिना प्रयतः यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निज्योतिरः शुक्ल षण्मासा उत्तरायणं तत्र प्रयतः गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिसता कृष्ण षण्मास दक्षिणायनं तत्र चादं संज्योति योगी प्राप्य निवर्तते शुक्लकृष्णे गतिः हेते जगतः शाश्वते मिते एकया यात्यनवृत्तिम् अन्यर्थते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वम् इदं विदित्वा योगी परं स्थानोपैति चाद्यम् इदं
इदं तु ते गुहितमं प्रवक्ष्यामि मनसि ज्ञानविज्ञानसहितं विज्ञात्वा मोक्षस्य शुभात् राजविद्या राजगुह्यं पवित्रमदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधाना पुरुषा धर्मशास्त्रपरन्तपा प्राप्मां निवर्तन्ते सर्वत्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाहं तेषु वसितः न च मस्तानि भूतानि पश्यमेकमेश्वरं भूतभृन्न च भूतस्थ ममात्मा भूतभावनः यथाकाशसितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मस्तानि त्वपधारया सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वामवश्यं विसृजामि पुनः पुनः भूतग्रामं इमं कृष्णम् अवश्यं प्रकृतिर्वशात् न च मां तानि कर्माणि निबन्धन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मया दक्षिण प्रकृति सुविते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तन्माश्रितं परं भावम् अजानन्तो मम भूतमहेश्वरम् मोगाशामोगकर्माणं मोगज्ञानविचेतसं राक्षसीमासीं च प्रकृतिमोहिनीं श्रिताः आत्मनस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्ते न मनसो ज्ञात्वा भूतदमभयं सततं कीर्तयन्तो मां यत्नतश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मां उपासते एकत्वेन पृथक्त्वेन बहुधा विश्रुतो मुखम् अहं कृतरहमज्ञ स्वतः मम शुद्धम् मन्त्रोऽहम् अहमिवाज्यम् अहमग्निहमुतम् इदाहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रम् ओङ्कार सामयज्यदेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं श्रुत् प्रभो प्रलयस्तान् विधानं बीजमव्यम् तपाम्यहममर्षं निगृह्णामि उत्सृजामि च अमृतं च मृत्युश्च सहसच्चाहमर्जुन त्रैविद्या मां समपापूतपापः यज्ञैरिश्वा सर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुनन्दलोकम् अश्नन्ति दिव्यान् दिव्यदेव भोगान् ते तं मुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रैधर्मनुप्रपन्ना गता एवं त्रैधर्ममनुप्रपन्ना गता गतं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जना परिपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्य देवता भक्तः यजन्ते सिद्धान्विताः ते मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं सर्वज्ञानं भोक्ता च प्रभरेव च न तु मामभिजानन्ति तत्त्वेन तश्च्यवन्ति ते यान्ति देवव्रता देवान् पितुं यान्ति पितृव्रताः भूतानि यान्ति भूतेज्य यान्ति मध्यजनोपमां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तुत्वम् अश्नामि प्रयतात्मनः यत् करोषि दशनासि यज्जुहोषि ददासि यत् तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुफलैरेवं मोक्षस्य कर्मबन्धनैः सन्न्यासिकृतात्मा विमुक्तो मां पश्यसि समोहं सर्वभूतेषु न मे द्वेषोऽसि न प्रियः ये भजन्ति मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् दुराचारो भजते माम् अन्यभाव सादरेव सम्मन्तव्यः सम्यक् व्यस्तो हि सः क्षिप्रं भवधर्मात्मा शिष्यत् शान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मामि पार्थ विपाश्यते येऽपि स्युः पापयोनयः श्रियो वैश्याः सता शूद्रतेऽपि यान्ति परां गतिं किं पुनः ब्राह्मणाः पुण्या भक्ताराजेशस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मध्यजिं मां नमस्कुरु मामे वैश्यसि युक्तोऽयम् आत्मनमत्परायणः भूयेव महाभवो शृण्मे परं वचः यद्देहं प्रीयमाणाय वक्ष्यामि च काम्यया न मे विदुः स्वर्गणा प्रभवन्न महर्षयः अमादिदेवानां महर्षीणां च सर्वशः इममजन्मनादि च वेत्ति लोकमहेश्वरम् असन्मूढस्संवन्तेषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानं सम्मोह क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानम् ईशोषः भवन्ति भावभूतानां मत्तेव पृथग्विधाः महर्षि सप्तपूर्वे चत्वारो मनवस्तथा मद्भावा मनसा जाता येषां लोके मा प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन युगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधावः समन्विताः मच्चित्ता मद्गतप्राणा बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सतयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियुगं तं येन माम् उपयान्ति ते ददामि बुद्धियुगं तं येन माम् उपयान्ति ते तेषामेव अनुकम्पार्थम् अहमज्ञानजं तमः नाशयामि आत्मभावस्तु ज्ञानदीपेन भासता परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुः स्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं च विब्रवीषिणे सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव नहि ते भगवन् व्यक्तिं विदुर्देवानदानवाः स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां संव्याप्य तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषुच भावेषु चिन्त्योऽसि भगवन्मया विस्तरेण आत्मनोयोगं विभूतिं च जनार्दन भूयः कथयितुर्हि शृण्वतो नास्ति मे भृतं हन्तते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानां मन्त्र एव च
आदित्यानामहं विष्णु ज्योतिषां प्रवरं शुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि नित्येषु यक्षरक्षसां रुद्राणां शङ्करश्चास्मि नित्येषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरुषां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानां हं स्कन्दसरसामस्मि सागरः महर्षीणां भृगुरां गिरामस्मैकमक्षरं विज्ञानं जपयज्ञस्य साराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथसिद्धानां कपिलो मुनिः उच्चैश्रवशोष्मानां विद्यमामं त्वद्भवम् ऐरावतं गजेन्द्राणां नराणां च नाराधिपम् आयुधानां वज्रं देनांस्मि कामधुक् प्रजनशास्मि सर्पाणां वासुकी अनन्तशास्मि नागानां वरुणो यादसामहं पितॄणां वर्यमा चास्मि यमसन्नमितामहं प्रह्लादशास्मि दैत्यानां कालकलयितामहं मृगाणां च मृगन्धुहं वैनतेशपक्षिणां पवनपवतामस्मि रामशस्यभूतामहं जक्षाणामग्रस्यास्मि सोत्सामस्मि जाह्नवी सर्गाणाम् आदिरन्तस्य मध्यं च वामर्जुन आध्यात्मविद्याविद्यानं वादप्रवदतामहम् अक्षराणामकुलस्मिन् द्वन्द्वसमासिकस्य च अहमिवाक्षे कालदातं शतमुख मृत्युसरोरश्चान् भविष्यतां कीर्तिसिर्वाक्षनारीणां सुहृदमेधा दुतिक्षमा मृत्सां ततसाम्नां गायत्री चन्दसामहं मासानां मार्गशीर्षं ऋतूनां कुसुमाकरः द्यूतं चलितां तेजस्तेजस्विनामं जीवस्मि व्यवसायस्मि सत्त्वं सत्त्वतामहं ऋषीणां वासुदेवस्य पाण्डवानां धनञ्जयः मुनीनामप्यं व्यासः कवीनां शनाकविः दण्डोदमितामस्मि रीतिरस्मि जीविष्टां मौनं च व्यास्मि ज्ञानं ज्ञानं ज्ञानवतामहं इच्छाप्सर्वभूतानां बीजं तदमर्जुन न तस्य विनयात् मैं भूतं चराचरं नातोऽस्मि दिव्यानां भूतानां परन्तप ईशतो उद्देश्य प्रोक्तो विस्तरविस्तरो मया यद्यद् बुद्धिमत्तत्त्वं श्रीमदूर्जितमेव तत्तदेव अवगच्छत्वं मम तुजं सम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुनविष्टभ्यामिदं कृष्णम् एकांशेन स्थितो जगत् मदनुग्रहाय पुण्यक्षमदत्तसञ्चितं मित्त्वयुक्तं वचसेन मोह्यमिकृतं मम वहाप्ये भूतानां श्रुतविश्वरसं तत्त्वकल्पतराक्षमात्मविचाव्यम् येमेतद्यथातत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे तच्चक्यं मया दृष्टमिति प्रभो योगेश्वर तत्त्वमेतं दर्शयात्मनं व्यं पश्यमे पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्या नानावर्णाकृतीनि च पश्चादित्यान् वसुन्दुद्धान् अश्नुमरुतस्तथा बहुन्न दृष्टपूर्वान् पश्चाश्चराणि भारत एकस्यं जगत्कृष्णं पश्चाद् सचराचरं मम देहि गुडाकेशश्चान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्यमे योगमेश्वरम् ये मुक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयामास पार्थाय परम रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् ये मुक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयामास पार्थाय परम रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेत्युगपदुत्थिता यदि भासदृशी स्यात् भासस्य महात्मनः तत्रैकस्थं जगत्कृष्णं प्रभक्तमनेकधा अपश्यद् देवदेवस्य शरीरे पाण्डवस्तदा ततः विस्मयाविष्टः पृष्ठरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत पश्यामि देवांस्तव देवदेहे सर्वान् तथा भूतविषयसङ्घान् ब्रह्माण्डमीशं कमलासनस्सन् ऋषींश्च सर्वानुर्गाश्च दिव्यान् अनेकबाहुदुर्वक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलोकात् द्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं विधानं त्वमव्ययः शाश्वत धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकोत्तरं प्रवृत्तं महात्मन् अमी त्वां सुसङ्गाः विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्गाः सोति त्वां सतिपुष्कलाभिः रुद्रादित्यावसवो ये च साध्याः विश्वेश्विनो मरुतश्चोषपाश्च गन्धर्वेक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुक्त्रनेत्रं महाबाहो बहुबाहुरूपादं बहुदरं बहुदंष्टाकरालं दृष्ट्वा लोकाः प्रवृत्ताः सताहं नभस्पृशं दीप्तम् अनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रवृत्तान्तरात्मा द्युतिं न विद्यामि शं च विष्णो दंष्टाकराणि च ते बुकानि दृष्टो कालानि सन्निभानि दिशो न जाने न लभे च चर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावमे बालसङ्गैः भीष्मो द्रोणसूतपुत्रस्तथासो सहस्मदीयैरपितुमुखैः उक्तानि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विज्ञादर्शनान्तरेषु सन्दुष्यन्ते चूर्णिते उत्तमाङ्गैः यथा नदीनां बहुम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राणि अभिज्वलन्ति यथा प्रदीप्तं जलनं पतङ्गाः विशन्ति नाशय समृद्धवेगाः तथैव नाशय विशन्ति लोकाः तवाभ्युक्तानि समृद्धवेगाः यस्य गसमानसमन्तात् लोकान् समग्रान् वदनैर्जलद्भिः तेजोभिरापूर्य जगत्समग्रं वास्तव गृहा प्रतपन्त विष्णो
आख्याहि को भवान् गुरुरूपः नमोऽस्ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं नहि प्रजानामि तव प्रवृत्तिं कालोऽस्मि लोकक्षये कृतप्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुन् भुङ्क्ष्व राज्यं समृद्धं मयैवेति नेथा पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा ज्ञानपि योधवीरान् मया हतांस्त्वं जहिमां यतिष्ठ युद्धस्वजेतासिरण सपत्नान् एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्मानकिरीटी नमस्कृत्वा भूये एव आह कृष्णं स गद्गदं गीतभीतः प्रणम्य स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यति अनुरजते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमसन्ति च सिद्धसङ्गाः तस्माच्च तेन न मेरन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सहसत् तत्परं यत् त्वमादिदेव पुरुषपुराण त्वमस्य विश्वस्य प्रणिधानं पितासि वेद्यं च परं च धाम त्वयततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वर्णशशाङ्क प्रजापतिस्वं प्रपितामहश्च नमो नमस्ते सुसहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः प्रस्थातः पृष्ठतस्ते नमोऽस्तुते सर्वतेव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं स्वाप्नोषि ततो सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता अजानता महिमानं अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि इच्छावहासार्थं सत्कृतस्य विहारस्य भोजन एको तो वाप्यचितत्सक्षं तच्छामे त्वामप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्कर्या न त्वत्समोऽस्य बद्धकुतोऽन्य लोकत्रयेऽप्य न त्वत्समोऽस्य बद्धकुतोऽन्यः लोकत्रयेऽप्य प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादे त्वाममीशमीड्यं पिते पुत्रस्य सखे सख्यु प्रिययारसि देव सोढुम् अदृष्टपूर्वं हृस्तोष्मि दृष्ट्वा भयेन च प्रतित्तं मनोमि तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रभावभव विश्वमूर्ते मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् वेदज्ञाध्ययनेन दानेन च क्रियाभिन्नतुपविग्रहैः एवं रूपशक्यम् अहं लोके द्रष्टुं त्वन्येन कुरु प्रवीर माते व्यथा मा च विमूढभावो दृष्ट्वा रूपगुरुमिदमुवेदं विभेदभिः प्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य इत्यर्जुनं वासुदेवस्ततोक्त्वा सकं रूपं दर्शयामास भूयः आश्वासयामास च वीतमेनं भूत्वा पुनः स्वयं कुर्मात्मा दृष्ट्वेदं मानुषं रूपं तव स्वयं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः तां वेदेन तपसा न दानेन चेज्य शक्य एवं विदो द्रष्टुं विश्वानसि मां यथा भक्त्या त्वन्यया शक्य अहम् एवं विदो जातुं दृष्टुं च तत्त्वेन प्रविष्टुं च परन्तप मत्कर्म कुरु तत्परमो मद्भक्तसङ्गवर्जितः निर्वैरः सर्वभूतेषु यस्य मामेति पाण्डव एवं सद्युक्तः भक्त्वा स्वं परिपासते ये चापेक्षरं वित्तं तेषां के वित्तं मां मयि आवेशं मनो मां नित्युक्त्वा उपासते शतया परिपेता तेमे युक्ततमामताः एतक्षरमनिर्देशं वित्तं परिपासते सर्वत्रकं चिन्त्य कूटसमचलं ध्रुवं सन्यमेन्द्रग्रामं सर्वत्र सम्बुद्धय ते प्राप्नुवन्ति मां सर्वभूते ते रताः क्लेशोऽधिकतरस्तेषां व्यक्तासक्तिचेतसाम् अव्यक्ता हि गतिर्दुःखं देवद्भिराप्ति एतत् सर्वाणि कर्माणि मयि सन्निसमत्पराः अनन्येनैव योगेन मां ध्यायन्तु तेषां
तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मया विश्यते चेतसा मय्येव मनादत्स्व मयि बुद्धिं निवेशय मय्येव मनादत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अतो ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मां चाप्तुं धनञ्जय अभ्यासेऽपि समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमाप्स्यसि अथ इत्यप्रशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततो कुर्यात्मवान् श्रीयो ज्ञानाभ्यासात् ज्ञानध्यानं विशिष्यते ध्यानात् कर्मफलत्यागत्यागच्छान्तरन्तरम् द्वेष्टा सर्वभूतानां मैत्रकरुणेव च निर्ममो निरङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मयर्पितं मनोबुद्धिर्मामे वैश्यत्य संशयः यस्मान्नोदिजते मयर्पितं मनोबुद्धिर्यो मद्भक्तस्य मे प्रियः यस्मान्नोदिजते लोको लोकान्नोदिजते च यः हर्षामर्षभयद्वेगे मुक्तोऽसि च मे प्रियः अनपेक्षशुचिदक्ष उदासीनो कर्तव्यतः सर्वारम्भपरित्यागी यो मद्भक्तस्य मे प्रियः यो न हृष्यति न द्वेष्यति न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यस्य मे प्रियः समशत्रौ च मित्रे च समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गवर्जितः तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्य रमते भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतम् इदं यथोक्तं परिपासते श्रद्धानां मत्परमा भक्तास्तेऽतीव मे प्रियाः पुरुषं च क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव इदं शरीरं कौन्तेय क्षेत्रमिदभिधीयते एतद्यो विदितं प्राक्क्षेत्रज्ञे तद्विदः इदं शरीरं कौन्तेय क्षेत्रमिदभिधीयते एतद्यो विदितं प्राहुक्षेत्रज्ञे तद्विदः क्षेत्रज्ञं च मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञो ज्ञानं यत्तज्ज्ञानमतं मम तच्क्षेत्रं यच्छयादृक् विकारि यतश्चेत् स च यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिरुद्धे पृथक् ब्रह्मसूत्रपदेशेव हेतुमद्भिर्निश्चितैः महाभूतानि अहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं सङ्घातक्षेत्रना धृतिः एतत्क्षेत्रं समासेन स्वीकारमुदावृतम् अमानित्यम् अदम्भित्वम् अहिंसा चान्तिराज्यम् आचार्योपासनं शौचं स्थैर्यमात्मनिग्रहः इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् अनाङ्कार एव च जन्म विचजराव्याधि दुःखदोषानुदर्शनम् असक्तिर्नभिषङ्गपुत्रदारगृहादिषु नित्यं च संचित्तत्वम् इष्टानिष्टोत्पत्तिषु मयि चान्ययोगेन भक्तिरविचारिणि युक्तदेशसेवितम् अर्थर्जनसंसदि अध्यात्मज्ञानित्यत्वं तत्त्वज्ञानतद्दर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानमिति त्वन्यथा यैमित्यत् प्रवक्ष्यामि ज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म सत्तन सदुच्यते सर्वतः पाणिपां सर्वतोक्षिरमुखं सर्वतः श्रुतिमल्लोके सर्वमौक्ति तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं तरुणभुक्च निर्गुणगुणभुक्तु च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चातिके च तत् अविभक्तं च भूतेषु भक्तमुच्यसितं भूतभर्तु च तद्ज्ञेयं विष्णुर्विष्णु च ज्योतिषामपि तज्ज्योतितमसः परमुच्यते ज्ञानं येन ज्ञानगम्यं प्रतिष्ठितम् इति क्षेत्रं तथा ज्ञानं येन चोक्तं समासतः मद्भक्ते तद्विज्ञाय मद्भावयो उपपद्यते प्रत्यं पुरुषं च विद्यनादि उद्भावपि विकराश गुणाश विकरांश गुणाचे विविध प्रकृति संभवान कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुष सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसंगोऽस्य सहस्रद्योनि जन्मसु उपद्रशानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देशिनी पुरुषपर यं पुरुषं प्रकृति गुणैः सर्वथा वर्तमानोऽपि न स भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये अजानन्तः शुद्धान्यभ्युपासते तेऽपि चातितरन्त्येव मृत्युं चित्तपरायणाः यावत् संजायते किंचित् सत्त्वं सावरजङ्गम क्षेत्रक्षेत्रज्ञसंयोगात् तद्विदुर्दर्शभ सम सर्वेषु भूतेषु तिष्ठत् परमेश्वरं विनश्यत्स विनश्यन्तं यः पश्यति स पश्यति समं पश्यन्नि सर्वत्र समस्थितमीश्वरं नैनस्यात्मनात्मनं ततो याति परं गतिं प्रत्येव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्मिन् पश्यति तथैव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात्मनिर्तात् परमात्मायं येह शरीरस्योऽपि कौन्तेय न करोति न लिप्यते यथा सर्वतं सौक्ष्म्यादाकाशं नोपलिप्यते सर्वत्र अवस्थितो देहे तथात्मनोपलिप्यते यथा प्रकाशिते कृष्णं लोकविम्रविक्षेत्रं चित्रे तथा कृष्णं प्रकाशयते भारत चेतकेतज्ञोरेव मन्त्रज्ञानं चक्षुषा भूतभक्तिमोक्षं च ये विदुर्यान्ते परं भूय प्रवक्ष्यामि ज्ञानं ज्ञानमुत्तमं विज्ञात्वा मुनेः सर्वे परांसितिमितो गताः तं ज्ञानमुपाश्रित्य मम साधनमागताः सर्गे पुनरुपजायन्ते प्रलयन्ति च मम योनिर्म ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भव सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्ते सम्भवन्ति याः तासां ब्रह्मयोनि अम्बिजप्रदपिता सत्त्वं रजस्तम इति गुणाः प्रसम्भवा निबध्नन्ति महाबाहो देहि देहिनोऽव्यं तत्र सत्त्वं निर्मत्तात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसम्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनां तमसज्ञानजं विद्यमानं सर्वदेहिनां प्रमादस्य तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजकर्मणि भारत ज्ञानमविद्युत्तमं प्रमादे सञ्जयत्युत रजस्तमस्यानुभूसत्वं भवति भारत
रजसत्वं तमसेव तमसत्वं रजस्तथा सर्वद्वारेषु देशं प्रकाशोपजायते ज्ञानं यदा तदा विद्यात् बुद्धं च तिमित्युत लोभप्रवृत्तिरारम्भः कर्मणां स्पृहा रजसी तन्न जयन्ते विरुद्धे भरतर्षभा प्रकाशो प्रवृत्तिश्च प्रमोदो मोहो एव च तमसेतानि जयन्ते विरुद्धे कुरुनन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदा त्वमिदां लोकान् नमदान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसंगिषु जायते तथा प्रलयसमसि मूढयोनिषु जायते कर्मणि सुप्ते साहु सात्विकं निर्मलं फलं रसस्य फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जयते ज्ञानं रसो लोभे एव च तमस् सत्त्वात् सञ्जयते ज्ञानं रजसो लोभे एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च प्रमादमोहो तमसो भवतो अज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जगन्निगुणवृत्तिस्ताः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानि पश्यति गुणेभ्यश्च परं वेति मध्वां सोऽधि गच्छति गुणानि तानतीत्यतीन् देहि सम्भवान् जन्मच जरा दुःखे मुक्तमश्नुते कैलिङ्गैतीन् गुणानि तान् यथो भवति प्रभो किमाचार कथं चेतान् त्रीन् गुणान् वर्तते प्रकाशं च प्रवृत्तिं च मोहे च पाण्डव न दृष्टि सम्प्रवृत्तानि अनिवृत्तानि काङ्क्षति उदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्ते इत्येव तिष्ठति नेङ्गते समदुःखसुखस्य समलोष्टाश्मकाञ्चन तुल्यप्रिया प्रियो धीर तुल्येन्दात्मसंसतिः मानापमानयोस्तुल्यो तुल्यो मित्रारिपक्षे सर्वार्मपरित्याग गुणातीतः स उच्यते मां च योगं विचारेण भक्तियोगेन सेवते स गुणान् समतीते तान् ब्रह्मभूयाय कल्पते स गुणान् समतीते तान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य अव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य एकान्तिकस्य च ऊर्ध्वमूलमधशाकमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य प्रणानि यस्तं वेदवित् छन्दांसि यस्य प्रणानि यस्तं वेद स वेदवित् अधशोद्धं प्रसुतास्य शाखा गुणप्रवधा विश्ववालाः दशमूलानि संसुतानि कर्माणि बन्धिनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चाद्य सम्प्रतिष्ठा अश्वत्थमेनं सूरूढमुदं संगक्षेत्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये इतः प्रवृत्तिः प्रसुता पुराणी निर्माणमोहादितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्मुक्ताः सुखदुःखसंज्ञैः गच्छन्ति मूढाः पदमव्ययं तत् न तद्भासेते सूर्यो निश्शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममांशो जीवलोके जीवभूतसनातनः मनशिष्टानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति इच्छाक्रान्तिश्वरः गृहीत्वानि संयाति वायुगन्धानि वाशयात् श्रोत्रं चक्षुस्पृशनं च रसं ग्रहणमेव च अधिष्ठाय मनुष्याय विषयानुपसेवते उत्तरामतं चितं वापि भुञ्जानं वा गुणान्वितं विमूढानां पश्यन्ति ज्ञानचक्षुषा यदन्तो योगिनश्चैनं पश्यन्ति आत्मनवस्थितं यदन्तो तात्मानः नैनं पश्यन्ति चेतसः यदा इत्यगतं तेजो जगद्भासेते किल मिच्छधर्मसि चाग्नो तत्तेजो विद्यमाकं कामविश्य भूतानि धारयन्यं मोजसा पुष्णां चक्षुषि सर्व सोमभूत्वा रसत्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं सन्निविष्टः मत्तस्मृति ज्ञानमहोपन् सर्वस्य चाहं सन्निविष्टः मत्तस्मृतिज्ञानमपोहनं च सर्वस्य चाहं सन्निविष्टः मत्स्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत् वेदविदेव चाहं द्वाविमो पुरुषो लोके अक्षरक्षाक्षरेव च अक्षरः सर्वाणि भूतानि कूटस्थोऽक्षरोच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदावृतः यो लोकत्रयमाविश्य बिभत्य ईश्वरः यस्मात् क्षरमतीतोऽहम् अक्षरादिपिचोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजितं मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत अभयं सत्त्वसंसिद्धिः ज्ञानयुगव्यवस्थितिः दानधर्मशयज्ञस्य स्वाध्यायतत्पार्जम् अहिंसा सत्यमक्रोध त्यागशान्तिरपैशनं दयाभूतेश लब्धं माधवधीरचापलं तेजक्षमा द्वितिशौचमद्रोहो न तेजक्षमा द्वितिशौचमद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पो मानुषक्रोधपार्श्वमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीं दैवी सम्पदि मोक्षाय निबन्धः श्रीमता माशुच सम्पदं दैवीम् अभिजातस्य पाण्डव द्वौ सर्गो लोकस्मिन् दैवासुरेव च दैवोऽसुरप्रोक्त आसुरं पार्थमे शृणु प्रवृत्तिं च निवृत्तिं च जनान विद्रासरा न शौचं नापचाचरो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदारुणेश्वरम् अपरस्पृशम्भूतं किमनितकम् एतां दृष्टिमविष्टभ्य नष्टात्मा बुद्धिः प्रभवन्ति गुरुकर्माणि चया जगतो हिता कामाशीष दुष्पुरन्दमानमदान्विता महद्विद्वा सद्ग्रहण भवतेषु च वृता चिन्तामपरमयां च प्रणतां पाश्रिताः कामभोगपरमा एतावत् निश्चिता आशापाशचित्तैर्बद्धाः कामकृतपरायणाः ईन्ते कामभोगार्थम् अन्येन न संचयान् इदमद्य मया लब्धं प्राप्स्य मनोरथम् इदमस्ति इदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः निश्चयचापरणः प्रीश्वरोऽहमहं भुवि सिद्धो बलवान्
आड्य जनमानस्मि कोन्नस्य सदशोमय यक्षदास्य मोदिशेति ज्ञानमोहिताः अनेकचित्त भ्रांत मोहजाल समावृता प्रसक्ता कामभोक्ष फलन्ति नरकेषु आत्मसंभाविता सद्दा धनमानवदान्विता यजन्ति नाम यज्ञस्थितं विनिर्दिपूर्वकम् अहंकारं बलं जलं काम क्रोधं च संचिताम् आत्मपरदेश प्रदिशन्तु विषयकाः ताहनं दिशक्रूरान् संसारेषु नराधमान् क्षिपामजसर्मसुभाना आश्रिष्योनिषु आश्रिन्योन्मापन्नं मूढ जन्म जन्मानि माम प्राप्यैव ततो तन्मां माम प्राप्यैव कुन्ते ततो माम प्राप्यैव कुन्ते ततो यान्त्यतमां गतिं त्रिविधं नरकस्य दारुणाशमात्मनः कामक्रोधस्य ताल्बतस्मात् प्रेम त्यजेति एते विमुक्तः कौन्तेय तमोद्वार इति नरः आचरति आत्मनिष्ठेन तथ्याति परां गतिं ये शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स्य सिद्धिमाप्नोति न सुखं परां गतिं तस्मात् शास्त्रं प्रमाणते कार्यकार्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहारसि ये शास्त्रविधिमुत्सृज्य यजन्ते चिद्यान्विताः तेषाम् इष्टादुः आकृष्णसत्त्वं महारुजस्तमः त्रिविधा भवति श्रद्धा देहिनां स स्वभावजा सात्विकी राशि च सात्विकी राशि चैव तामसी चेति तां शृणु सत्त्वं रूपः सर्वस्य सिद्धः भवति भारत श्रद्धामयं पुरुषो योज्यस्य एव स यजन्ते सात्विका देवानक्षरक्षां सिरासः प्रीतान् बुधगुणाच्चने यजन्ते तामसा जनाः अशास्त्रविधं गुरुं तप्यन्ते तपो जनाः दम्भाकर्षमुक्ता कामरागफलान्विता कर्षयन्तु शरीरस्थं भूतग्रामचेतसः मां चैवान्तशरीरस्थं तान्वितसर्वश्रियान् आहारस्यपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्यपि तेषां वेदमुषुम् आयुष्यतु बलारोग्यस्य कुकृतिवर्धना रस्यासिग्धासिरहृदय आहारसात्विकप्रिया कट्टं लोलनातुष्णीक्षदाहिन आराराजसिष्टा दुःखशुकामे प्रदा याति अमुगधर सम्पूति परिषितं च यत् विशिष्टमपि चामेद्यं बोधनं तामसप्रियम् अपलकाङ्क्षिद्विज्ञो विदिष्टो युज्यते यष्टविवेति मनस्समाधाय सात्विकः अभिसन्धायत बलं धर्मात्मपि चैवेति युज्यते भक्तशिष्टतं विज्ञं विदरासं विधिहीनमसृष्टान्नं मदहीनमदक्षिणं शुद्धाविरदं यज्ञं तामसप्रचक्षते देवद्विजगुरु प्राज्ञ पूजनम शौचमार्जनम ब्रह्मचर्यम साचार्यं तपूज्यते अनुद्वेगं वाक्यं सत्यं प्रीतं चेत स्वाध्याय अभ्यसं च वामं तपूज्यते अनप्रसाद सुमितुमानमात्मनि ग्रह वासं च दरिते तपोमानसमुच्यते यदि पर्याप्तं तपसत्यं नरे फलकांक्षी विक्ते सात्विकं प्रचक्षते तत्कारमान पूजा तपोदम्बेन चैवेति क्रियते तदेह प्रोक्तं रासं चलमधुरं मूढग्रहणात्मति पीडया क्रियते तव परसचान्तं मदतां संदावृतं दातुमिति दानं दीयते अनुपकारणे देशकाले च पात्रे च दानं सात्विकं श्रुतम् इति प्रतिपकारान्तं पद्मदिशवा पुनः दीयते च परिकृष्टं तद्दानं रासं श्रुतम् अदेशकाले दानमपात्रेभ्यश्च दीयते असत्कृतमं ज्ञातं ततामसं दावृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिदस्मृत ब्राह्मणास्तेन वेदाश्च ज्ञाश्च विथा पुरा तस्मादोमि चित्ताहृते ज्ञानतपक्रिया प्रवर्तन्ते विधानुक्ता सततं ब्रह्मवादिनां तदित्तनभिसन्धाय फलमिति तपक्रियाः दानक्रिया च विधा क्रियते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च साहित्यं प्रयुज्यते प्रशस्ते कर्मणि तथा सज्जप्त पार्थयुज्यते यज्ञे तपसि दान च स्थिति सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येव विधीयते अशद्धावतं दत्तं तपसप्तं कृतं चेत् असदित्युच्यते पार्थ न च तत्प्रीतिर्नमिह सन्न्यासस्य महाभावो तत्त्वं च वेदितुं त्यागस्य च विशेष प्रतिशनिषुदिना काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्म प्रत्यां प्राहुस्त्यागं शिक्षणा त्याज्यं दोषोत्तेकं प्राहुर्मणीषिण यज्ञदानपकर्माणि त्याज्यमिति चापरे निश्चयं शृण्मे तत्र त्यागे भरतसत्तम त्यागे पुरुषवाग्रतमिति सम्प्रकीर्तितः यज्ञदानतपकर्म त्याज्यं कार्यमेव तत् यज्ञदानतपस्ये पावनानि मनीषिणां एतान्यप्तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ निश्चितमुत्तमत्वं नीतस्य तु सन्न्यासकर्मणो नोपद्यते महतस्य परित्यागतामसं परिकीर्तितः दुःखमित्येवेति कर्म कायक्लेशभयः त्यजेत् स कृत्वा रासं त्यागं नैव त्यागफलं लभेत् कार्यमित्येवेति कर्मनीतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्याग सात्विको मदः नद्वेष्टकुशलं कर्म कुशलेन अनुसज्जते त्यागी सत्समविष्टो मेधावी चिन्ह संशये न हि देवृता शक्यं त्यक्तुं कर्मणि विशेषतः विस्तु कर्म त्यागी सत्यागी च विधीयते अनिष्टम् इष्टम् इष्टं च त्रिविधं कर्मणत्वं त्यागिनां प्रीत्या न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि बोधमे पञ्चैतानि महाबाहो कारणानि बोधमे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम् अधिष्ठानं तदा कर्ता करणं च पृथग्विधं विधाश्च पृथक् दैवं च शरीरवाङ्मनोभिरित कर्म प्रारभते नर न्यायं वा पठितं वा पञ्चैते तस्य हितवत् तत्रयं सति कर्तारमात्मनं केवलं धियः पश्यत्य कृतबुद्धित्वात्मनः स पश्यति दुर्मतिः यस्य नाम कृतो भावबुद्धिर्यस्य न लिप्यते अत्वाप्स्यमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्ते त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः पृच्छते गुणसंख्यानि तावच्चुण्तान्यपि सर्वभूतेषु येनैकं भावम् अव्ययम् ईक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विधि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विधि राजसं यत्तु कृष्णवदेकस्मिन् कार्ये त्यक्तमहेतुकम् अतत्त्वात् वदाल्पं च तत्तामसं दावृतम् नीतं संग्रहितं रागदुष्टकृतम् अपलपरिप्सन कर्म यत्तत् सात्विकमुच्यते यत्तु कामप्सुना कर्म साङ्कर्णवा पुनः क्रियते बोलायसं तत्र आसं दावृतम् अनुबन्धं क्षेमीं सामन्वेक्षते पौरुषं मोहादारभ्यते कर्म इत्यतामसमुच्यते
संगुणवादी द्वितीयता समन्वित सिद्ध सिद्धो निर्विकार कर्ता साधिक उच्यते रागी कर्मबल प्रेम से लुब्धो हिंसात्मको शुचि हर्ष शोकांत कर्ता रस परिकीर्तितः युक्त प्राप्त शब्द चटुन स्मृति कोल सविषादी दीर्घ सूत्र च कर्ता ताम उच्यते बुद्धिर्भेदम दुते शेव गुणित सिद्धं शुनु प्रोच मानमशिष्येन प्रतित्वेन धनंजय प्रवृत्तिंच निवृत्तिंच कार्य कार्य भय भय बंधं मोक्षं च यावेति बुद्धि सपात सात्विकी या धर्म च में यथावत प्रजनाति बुद्धि सपात राशि अधर्म धर्म मित्यामन्ते संसारता सर्वता निपलता बुद्धि सपात सात तामसी द्वितीया यधारिते मन प्राणिति क्रिया योगिन व्यभिचारिण्या द्वितीय सपात सात्विकी यद धर्म कामर्थं द्वितीया धारयते तेजन प्रसंगेन पदाकांक्षी द्वितीय सपात सात राजसी यह स्वप्नं भयं शोकं विषादं मदमेव चरं मुच्यते दुर्मेधा द्वितीय सपात तामसी सुखं तिदानीं तुर्धं शृण्व प्रदर्शव अभ्यासाद्रमते तद्दुःखं तच्च निगच्छति एतदग्रे विष्णु परिणामं तोपं तत्सुखं सात्विकं प्रोक्तमात्मविद्य प्रसादं विषयेन्द्रिय संयोगात् एतदग्रे अं तोपं परिणामं विष्णु तत्सुखं आसंकृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रास्य प्रणोत्तं ततामसं दारुतं न तस्य पृथिव्यां वादिदेव विश्वात्मनः सत्त्वं प्रभुर्मुक्तं यदि विचारपूर्वणे ब्राह्मणक्षेत्रविषयां शूद्राणां च परन्तपकर्माणि पूर्वभक्तानि स्वभावप्रभैर्गुणैः शमोदमस्य पशुतं चान्तिराज्यमेव च ज्ञानं ज्ञानमासिक्यं ब्रह्मकं स्वभावजं शौर्यं तेजो दाक्षिण्यं विद्ये चापि पालनं दानमीश्वर भावश्रीकातं कर्म स्वभावजं कृषिकरोक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचरात्मकं कर्म शुद्धस्यापि स्वभावजं शेषकर्मण्यवृत्त संसिद्धि लभते न स्वकर्मविद सिद्धिं यथा विन्दते चुन यथा प्रवृत्तिर्भूतानां येन सर्वविदं ततं स्वकर्मणा तमभ्यच्च सिद्धिं विन्दते मानवः श्रेयांस दुर्गुणप्रधर्मः सुनिश्चितात् स्वभावनीतं कर्म कुरो नाप्नोति कल्बिषं तजं कर्म कौन्तेय स्वदोषमपि न त्यजेत् सर्वारम्भाः दोषेण दुर्मेनाग्निमावृता आसक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमं सिनेसेन गच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोधमे समासेन कौन्तेय निष्ठाज्ञानस्य अपरा बुद्ध्या विशुद्ध्या युक्तो द्वितीयात्मानं निम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो विदस्य च युक्तसेवी लघ्वा श्वेतवकायमानस ध्याने गोपुरुत्यं वैरिकं सम्भाषितः अहंकारं बलं दर्पं काम क्रोधं परिग्रहं विमुच्य निर्मशान्तो ब्रह्मभूया कल्पते ब्रह्मभूत प्रसन्नात्मनः सृजति न काङ्क्षति समसर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मां विजानाति यावन्यश्चास्मि ततो मां तत्त्वतो ज्ञातो विष्यति तदनन्तरं सर्वकर्माण्यपि सदा कुर्वन् मद्व्यपाश्रयं मत्प्रसादात् आप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सत्परः बुद्धियोगमुपाश्रित्य मच्चित्ते सततं मच्चित्ते सर्वदुर्गान् मत्प्रसादात् तरिष्यसि अथ चित्तं अहङ्कारात् न शोचितुमिच्छसि यदहङ्कारमाश्रित्य नयसि इति मन्यसे यदहङ्कारमाश्रित्य नयोच्यते मन्यसे मिथ्येष विषयास्ते प्रकृतिस्वामिनि युक्षति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं निजस्य महत् करिष्यसि विशोभतत् ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति ब्राह्मणेन सर्वभूतानि निरारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं द्वितीयात् गुहितरं मया विमृश्य एतद् अशेषेण इच्छसि तथा कुरु सर्वगुहितमम्भूय शृणु मे परं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्देजि मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्व पापेभ्यो मोक्षयिष्यामि मा शुचः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च अशुश्रूषुवाच न च मां विभ्रसीयति इदं परमं गुह्यं मद्भक्तेषु विधास्यति भक्तिमयी परां कृत्वा मामि वैश्यति असंशयः न च तस्मान् मनुष्येषु कश्चित् मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रीतिर्भुवि अधीशते चेम धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावान् स्वेश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कचिदेतत् श्रुतं पार्थ त्वया एकाग्रेण चेतसा कच्चिदज्ञानसमूहो प्रणश्यसे धनञ्जय नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादात् मया च्युता सितोऽस्मि गतसन्देहः करिष्ये वचनं तव नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादात् मया च्युता सितोऽस्मि गतसन्देहः करिष्ये वचनं तव इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमश्रोषम् अद्भुतमहर्षिणं व्यासप्रसादच्युतवान् एतद् गुह्यमं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संस्कृत्य संधृत्य संवादम् इमम् अद्भुतं केशवार्जुन्योः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्कृत्य संधृत्य रूपम् अत्यद्भुतं हरेः विस्मये मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूते ध्रुवानि तिर्मतिर्मम इति श्रीमद्भगवद्गीता श्लोक भगवान् परमेशानां भक्तिरव्यचारिणी प्राप्तं भुजमानस्य कथं भवति हे प्रभो श्रीविष्णुवाच प्राप्तं भुजमानो हि गीताभ्यासरतः सदा समुक्तस्य सुखीलोके कर्मणानोपलिप्यते महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति न निधनमभवत् गीताया पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवाश्चर्यस्य योगिनः पुनर्गाच्छये
गोपाल गोपिका वापि नारदोद्धव पार्षदैः साहाय्योजायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीता विचारस्य पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वीनिवसां सदैव हि गीताश्रीहं तिष्ठामि गीतामय च त्वं गुरुं गीताज्ञानं पश्यति लोकान् पालयाम्यहं गीता मे परमा विद्या ब्रह्मरूपान् संशयः अधर्मास्ताक्षराणि च संवाच पदात्मिका चिदानन्देन कृष्णेन प्रोक्ता संकुतोर्जुनं वेदत्रयी परानन्द तत्त्वार्थज्ञानसंयुता विष्टादशजपो नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं सल्पते तत्राति परं पदं पाठे समर्थे सम्पूर्णे तद्वदं पाठमाचरे तदा गोदानजं पुण्यं लभते नात्र तदा गोदानजं पुण्यं लभते नात्र संशयः त्रिभागं पठमानसंगासारफलं लभेते षण्चं जपमानस्य मेघफलं लभेते एकाध्यायं यो नित्यं पठति भक्तिसंयुतः दुर्लोकमाप्नोति गुणभूतो असेच्चरम् अध्यायं श्लोकपादं वा नित्यं ह्यः पठते नरः स याति नरताम्यं मन्मन्त्रं वसुन्धरे गीतया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौतिनेकं तद्दं वा श्लोकानां यः पठे नरः सिन्धुलोकमाप्नोति वैश्वानरमितं दृढं गीतापाठसंयुक्तो मृतमानुष्तां व्रजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम् इति चार्षन्मुक्तो म्रियमाणो गतिं लभेत गीता श्रवणासक्तो महापापैतोपवा वैकुण्ठं समाप्नोति विष्णुना स मोदते गीता तं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तस्य विज्ञेय देहान्ते परमपदं गीतामाश्रित्य भवो बुभुजनकादेः निधुतकल्मषालोके गीतया तः परमपदं गीतया पठनं कृत्वा महात्मनैव ये पठेत् वृथा पाठो भवेत् तस्य सेमैव उदाहृतः एतन्मात्म्य संयुक्तं गीताभ्यासं करोति यः स तत्फलमाप्नोति दुर्लभं गतिमाप्नुयात् श्रुतोवाच महात्म्यैतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेत् यस्य युक्तं तत्फलं लभेत् इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम्। ओम श्री परमात्मने नमः। सर्वमेतत् श्रीकृष्णार्पणमस्तु। हरि ओम।